हरिः ॐ। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। अध पुरुषो ह वै नारायणो अकामयतः प्रजा सृजेयेति। नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च। खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी। नारायणात् ब्रह्मा जायते। नारायणात् रुद्रो जायते। नारायणादिन्द्रो जायते। नारायणात् प्रजापतयः प्रजायन्ते। नारायणाद्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि। नारायणादेव समुत्पद्यन्ते। नारायणे प्रवर्तन्ते। नारायणे प्रलीयन्ते। एतदृग्वेदशिरोधीते। ॐ अध नित्यो नारायणः। ब्रह्मा नारायणः। शिवश्च नारायणः। शक्रश्च नारायणः। द्यावा पृथिव्यौ च नारायणः। कालश्च नारायणः। दिशश्च नारायणः। विदिशश्च नारायणः। ऊर्ध्वं च नारायणः। अधश्च नारायणः। अन्तर्बहिश्च नारायणः। नारायण एवेदगुं सर्वं यद्भूतं यच्च भव्यं। निष्कळङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः। न द्वितीयोऽस्ति कश्चित्। य एवं वेद स विष्णुरेव भवति। स विष्णुरेव भवति। एतद्यजुर्वेदशिरोधीते। ॐ इत्यग्रे व्याहरेत्। नम इति पश्चात्। नारायणायेत्युपरिष्ठात्। ओमित्येकाक्षरम्। नम इति द्वे अक्षरे। नारायणायेति पञ्चाक्षराणि। एतद्वै नारायणस्याष्टाक्षरं पदम्। यो ह वै नारायणस्याष्टाक्षरं पदमध्येति। अनपब्रुवः सर्वमायुरेति। विन्दते प्राजापत्यगं रायस्पोषं गौपत्यम्। ततो अमृतत्वमश्नुते। ततो अमृतत्वमश्नुत इति। य एवं वेद। एतत् सामवेदशिरोधीते। ॐ प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम्। अकार उकारो मकार इति। तानेकधा समभरत्तदेतदोमिति। यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात्। ॐ नमो नारायणायेति मन्त्रोपासकः। वैकुण्ठभुवनलोकं गमिष्यति। तदिदं परं पुण्डरीकं विज्ञानघनं। तस्मात् तडिदाभमात्रं। ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनों सर्वभूतस्थमेकं नारायणं कारणपुरुषमकारणं परब्रह्मों एतदधर्वशिरो योधीते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति तत्सायं प्रातरधीयानः पापो अपापो भवति माध्यं दिनमादित्याभिमुखो धीयानः पञ्चमहापातकोपपातकात् प्रमुच्यते सर्ववेदपारायणपुण्यं लभते नारायण सायुज्यमवाप्नोति श्रीमन्नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ओम्।